सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। हरि ओम। इदं विष्णुर्बीजकरामे त्रेधानि दधे पदम् समूढमस्य वाग्गुसुरे स्वाहा। श्रीरामचन्द्रचरणौ मनसा स्मरामि, श्रीरामचन्द्रचरणौ वचसा गृह्णामि, श्रीरामचन्द्रचरणौ शिरसा नमामि, श्रीरामचन्द्रचरणौ शरणं प्रपद्ये। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा, गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। प्रातः पूजनार्थे गन्धाक्षतपुष्पैः सम्पूज्य अथ धूपः। वनस्पतिरसोद्भूतो गन्धाढ्यो गन्ध उत्तमः। आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। धूपमाघ्रापयामि। साज्जञ्जवर्ति संयुक्तं वह्निना योजितं मया। दीपं गृहाण देवेशो त्रैलोक्यतिमिरापः। दीपं दर्शयामि। धूपदीपान्तरेण उपहारनैवेद्यं निवेदयामि। चतुरस्त्रमण्डलं कृत्वा तदुपरि नैवेद्यपात्रं निधायो गायत्रीमन्त्रेण पात्रान् संप्रोक्ष्य धेनमुद्राम् अमृतीकृत्य ग्रासमुद्रया ॐ प्राणाय स्वाहा, ॐ अपानाय स्वाहा, ॐ व्यानाय स्वाहा, ॐ उदानाय स्वाहा, ॐ समानाय स्वाहा, ॐ ब्रह्मणे नमः। नैवेद्यमध्ये पानीयं समर्पयामि। पुनर्नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा, ॐ अपानाय स्वाहा, ॐ व्यानाय स्वाहा, ॐ उदानाय स्वाहा, ॐ समानाय स्वाहा, ॐ ब्रह्मणे नमः। नैवेद्यं निवेदयामि। हस्तप्रक्षालनं समर्पयामि। मुखप्रक्षालनं समर्पयामि। करोद्वर्तनार्थे चन्दनं समर्पयामि। सद्गुरु साईनाथ देवताभ्यो नमः। प्रार्थनापूर्वक नमस्कारं करोमि। तथा च मङ्गलनीराञ्जनदीपं दर्शयामि। शिर्डी माझे पंढरपूर साई बाबा रमावर, बाबा रमावर, साई बाबा रमावर। शुद्ध भक्ती चंद्र भागा भाव पुंडलिक जागा, पुंडलिक जागा, भाव पुंडलिक जागा। याहो याहो अवघे जन करू बाबांसी वंदन, साईंसी वंदन करू बाबांसी वंदन। गणू म्हणे बाबा साई धाव पाव माझे आई, पाव माझे आई, धाव पाव माझे आई। श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय।